श्रीलक्ष्मीस्तोत्रम् देवकृतम् शमस्य भगवत्तम्य क्षमाशीले परात्परे शुद्धस्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्ष सुहत्प्रदम् शमस्य भगवत्तम्य क्षमाशीले परात्परे शुद्धस्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं
सस्वधर्ममोक्ष सुहत्प्रदम् शमस्य भगवत्तम् क्षमाशीले परात्परे शुद्धस्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परम ऐश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्ष सुहत्प्रदम् शमस्य भगवत्तम् क्षमाशीले परात्परे शुद्धस्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परम ऐश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्ष सुहत्प्रदम्
शमस्य भगवत्तम्य क्षमाशीले परात्परे शुद्ध स्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परम् ऐश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्षसुहत्प्रदं शमस्य भगवत्तम्य क्षमाशीले परात्परे शुद्ध स्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परम् ऐश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्षसुहत्प्रदम्
शमस्य भगवत्तम्य क्षमाशीले परात्परे शुद्ध स्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परम ऐश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्ष सुहत्प्रदम् शमस्य भगवत्तम्य क्षमाशीले परात्परे शुद्ध स्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परम ऐश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्ष सुहत्प्रदम्
शमस्य भगवत्तम्य क्षमाशीले परात्परे शुद्ध स्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परम् ऐश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्षसुहत्प्रदम् शमस्य भगवत्तम्य क्षमाशीले परात्परे शुद्ध स्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परम् ऐश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्षसुहत्प्रदम् शमस्य भगवत्तम्य
क्षमाशीले परात्परे शुद्धस्तौ स्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते तव्या विना जगत्सर्वं मृत्यतुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्मं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मृत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दावन वने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगृहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवता सर्वा मुनयो मनुवस्तथा रुरुर्दुर्नर्मवदना शुष्ककण्ठोष्ठतालुका इति लक्ष्मीस्त्वं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसतां सतीं सुशीलां सुन्दरी रम्या मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परम ऐश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो भवेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं सस्वधर्ममोक्ष सुहत्प्रदम् इति श्रीदेवकृतं श्रीलक्ष्मीस्तोत्रं सम्पूर्णम्।